നാരായണ ായണ അഖിഗു നമസ്തേ നാരായണീയം ദശകം നാൽപ്പത്തി മൂന്ന് തൃണാവർത്തമേ ഗതാഗുരുമരുപുരനാദവോട ഗാഢാതിരുൂഢ ഗരിമാണമപാരയന്തി മാതാതായ ശയേ ഇതംബത്തെതി ध्यायन्द्यचेष्टद गृहेषु निमिष्ट शङ्का तावद्विदूरम् उपकर्ण्यत घोरगोष व्यासुम्पिपांसुपणली परिपूरिताशक वात्यावभुः स किल दैत्य वरस्तृणावर्धाख्यो जकार जनमानस हारिणम् त्वाम् उत्तामपांसु तिमिराहदृष्टिपाते द्रष्टुम् किमप्यकुशले पशुपाललोके हा बालकस्य किमिति तुदुपान्दमाप्ता माता भवन्दम् अविलोक्य भृशम् रुरोध तावत्स दानववरोऽपि च दीनमूर्तिः बावत्खभार हरिधारण लूनवेगः सङ्गोचमाप तदनुच्छदपांसु गोषे गोषेव्यथायद भवननी निनादः रोदोपकर्णनवशाद् उपगम्यगेहम् क्रन्दत्सुनन्दमुख गोपकुलेषु दीनक त्वाम् दानवस्त्व किल मुक्तिकरम् मुमुक्षुः त्वय्यप्रमुञ्जदि पपादवियत्प्रदेशात् रोदाकुलाः तदनु गोपगणाबहिष्टपाषाणपृष्टभुवि देहमधिस्तविष्टम् प्रैच्छन्द हन्द निबतन्द अक्षीणमेव च भवन्दमलम् हसन्दम् ग्रावप्रपाद परिपिष्ट गरिष्ट देह प्रष्टासु दुष्टदनुजोपरि पृष्टहासम् आज्ञानमम्बुजकरेण भवन्तमेत्य गोपादुदुर्गिरिवरादिवनीलरत्नम् एकैकमाशु परिगृह्य निकामनन्दन् नन्धादिगोपरिदब्द इचुम्पिताङ्गम् आदातु काम परिषङ्गिद गोपनारी अस्थाबुजप्रपदिदम् प्रणुमो भवन्दम् भूयोऽपि किम् नु कृणुम प्रणतार्तिहारी गोविन्द एव परिपालयथात्सुदम् नख इत्यादिमादरपितृप्रमुखैस्तदानीम् सम्प्रादितस्त्वदवनाय विभो त्वमेव वातात्मकम् दनुजमेव मयि प्रदून्वन् वातोद्भवान् मम गतान् किम्बा करोमि पुनरप्यनिलालयेश निःशेषरोगशमनम् मुपुरर्तये त्वाम् नारायणा अखिलगुरो गुरो भगवन् नमस्ते सर्वत्र गोविन्दनाम सङ्गीर्तनम् गोविन्दा गो हरे कृष्णा குருவாயிரப்பா, நாராயணா நாராயணா நாராயணா